रचितं स्वप्नोदितम् देशिकानुग्रहोत्तुङ्गतरङ्गशिशिराशयः निवसामि निजानन्दपरिपूर्णैकभूमनि देशिकानुग्रहोत्तुङ्गमत्तमातङ्गमस्तकम् आरुह्य विहराम्यात्मपदे समरसोज्ज्वले देशिकानुग्रहोत्तुङ्गगिरिशृङ्गमुपेयुषः तृणवद्भाति मे सर्वं जगदत्यल्पमाततं देशिकानुग्रहोदारग्रहग्रस्तात्मवानहं। न किञ्चिदपि जानामि जगदेतच्चराचरम् देशिकानुग्रहोदारवेत्रोदस्तमनोग्रहः विजानामि जगत्सर्वमात्मात्रतयाधुना देशिकानुग्रहोदारतरणिप्रसरोद्भवे स्वानन्दैकरसंवीक्ष्य समुल्लसितमद्भुतं देशिकानुग्रहोदारतुषारकिरणोदये आश्चर्यमान्तरां भोजमुन्निद्रमभवन्मम देशिकानुग्रहोदारदावानललता भृशम् दग्ध्वा शेषं जगज्जालमलं मां शीतयत्यहो देशिकानुग्रहोदाररवितप्तमनोमरौ स्वानन्दकन्दलः कश्चित् आश्चर्यमुदभूत् देशिकानुग्रहोदारसमीरे वाति सर्वतः मम चित्तमहाम्भोधिश्चित्रं न स्पन्दते कुतः देशिकानुग्रहोदारदारैः सन्ततसङ्गिनः मम भावे मनोलीनं निवृत्ताशेषवृत्तिकम् देशिकानुग्रहोदार पीताम्बरधरस्य मे शीततापादिभिर्दुःखं कथं सङ्घीभविष्यति देशिकानुग्रहोदारसाम्राज्याधिपतेर्मम अशेषमभवद्वश्यमतः किमपिशेषतः देशिकेन्द्रकृपाखड्गखण्डिताशारिमण्डलः अखण्डितनिजानन्दमण्डले निवसाम्यहम् शान्तभीतिश्चराम्यन्तरात्मकान्तारसन्ततौ देशिकेन्द्रकृपा खड्गविलूने ज्ञानपादपे संसारघोरवेतालः क्वगतो वा न वेद्म्यहम् देशिकेन्द्रकृपाचन्द्रचन्द्रिका संसारसौरसन्तापं नैवाहं वेद्मि किञ्चन देशिकेन्द्रकृपाचन्द्रसमेधितचिदम्बुधौ निमग्नोऽहं न पश्यामि स्वभिन्नं वस्तु किञ्चन देशिकेन्द्रकृपाचन्द्रनिरस्तान्तस्तमस्ततिः किमप्यहं न पश्यामि किमाश्चर्यमभूदिह देशिकेन्द्रकृपाचन्द्रप्रफुल्लानन्दकैरवम् आघ्रायाघ्राय हृष्यामि स्वात्मन्येव मुहुर्मुहुः देशिकेन्द्रकृपाचन्द्रद्रुतचन्द्रोपलान्तरः विश्रान्तिमाप्तवानस्मि विज्ञानैकरसे पदे कृतार्थोऽस्मि कृतार्थोऽस्मि देशिकानुग्रहादहम् अतः सर्वे जना यूयम् उपाध्वं देशिकोत्तमम् इति स्वप्नोदितां निष्ठाम् अनुस्मरति यः पुमान् सोऽसौ सत्यपरानन्दपदवीं याति पावनी इति श्रीसदाशिवेन्द्रसरस्वती रचितं स्वप्नोदितं सम्पूर्णम्